अभिवादये। अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य सेशेल्स् देशस्य यात्रायां भवेत्। सेशेल्स् देशे राष्ट्रिय दिवस स्वर्ण जयन्ती समारोहे प्रधानमन्त्री मोदी मुख्यातिथित्वेन भवेत् सम्मिलितः। सेशेल्स् देशस्य राष्ट्रपतिना समं द्विपक्षीय वार्तां समाचरेत्। सममेव तत्र राष्ट्रियां महासभामपि सम्बोधयेत् प्रधानमन्त्री मोदी। गृहमन्त्रिणः अमितशाहस्य गुजरात यात्रा अद्य। राज्ये भारत टैक्सी इत्येतस्य कुर्यात् शुभारम्भमसौ। अत्रान्तरे विभिन्नानां विकास योजनानामपि कुर्यात् समीक्षां गृहमन्त्री। शान्तिवार्ता मध्ये संयुक्तराज्य अमेरिका देशेन कृतम् ईरान देशमालक्ष्य आक्रमणं। स्ट्रेट ऑफ होर्मुज़ इत्यत्र परिवहनपोते जातस्य आक्रमणस्य प्रत्युत्तरे कृतं गतम् एतदाक्रमणम्। वेनेजुएला देशे समनुभूतं गतः विनाशकारी भूकम्पः। मृतकानां संख्या समेध्य भूयोपि 90 सञ्जाता। ध्वंसितेषु भवनेषु सहस्रशः जनानाम् अन्वेषणमस्ति जायमानम्। तावत् देशाय सततं प्रदीयमाना अस्ति अन्ताराष्ट्रिया सहायता। फीफा वर्ल्ड कप इत्येतस्यां प्रतियोगितायां जायमाना अस्ति रोमाञ्चकरी स्पर्धा। उस्मान डेम्बेले इत्येतस्य अद्भुत प्रदर्शन पुरस्सरं फ्रांस दलेन नॉर्वे इति दलं पराजितम्। तावत् सेनेगल इत्येतेन दलेन इराक दलं पराजित्य सविशेषं प्राप्तः जयः। साम्प्रतं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य सेशेल्स् देशस्य त्रिदिनात्मिकीं यात्रां कुर्यात्। प्रधानमन्त्रिणः एषा राजकीय यात्रा राष्ट्रपतेः डॉक्टर पैट्रिक हर्मनी इत्येतस्य निमन्त्रणे समाचर्यमाणा अस्ति। स्वीये यात्रावधौ प्रधानमन्त्री मोदी सेशेल्स् देशस्य राष्ट्रिय दिवसस्य स्वर्ण जयन्ती समारोहे मुख्यातिथित्वेन उपस्थितः भवेत्। अवधेयं यत् भारत सेशेल्स् देशयोः मध्ये सुदृढ सहभागितां प्रदर्शयितुं भारतीय नौसेनायाः पोतद्वयम् अथ सैन्यसमूहः अपि समारोहे सहभागितां करिष्यति। एतदतिरिच्य प्रधानमन्त्री तत्र सेशेल्स् देशस्य राष्ट्रियां महासभामपि सम्बोधयेत्। सहैव तत्र देशस्य राष्ट्रपतिना समं प्रधानमन्त्री नरेन्द्र मोदी द्विपक्षीये सहयोगे समाचर्यमाणायाः प्रगतेः समीक्षां कुर्यात्। निजयात्रावधौ प्रधानमन्त्री मोदी तत्र भारतीयं समुदायमपि मिलेत्। तत्रैव प्रधानमन्त्री नरेन्द्र मोदी सामाजिके सञ्जालपटले एक्स इत्यत्र कोलंबिया देशस्य नवनिर्वाचिताय राष्ट्रपतये एबेलार्डो डेला एस्प्रिएला इत्येतस्मै राष्ट्रपतिनिर्वाचने विजयमभिलक्ष्य शुभकामनाः प्रदत्तवान्। प्रधानमन्त्री एक्स इत्यत्र लिखितवान् यत् कोलंबिया राष्ट्रपतये एबेलार्डो डेला एस्प्रिएला इत्येतस्मै निर्वाचने विजयार्थं हार्दिक्यः शुभकामनाः। भारतं कोलंबिया देशेन समं निज गहनमित्रतायै महत्त्वं प्रददाति। या हि खलु सहस्रेषु क्षेत्रेषु अनेकेषु क्षेत्रेषु अनारतं समेधमाना अस्ति। अहं भवतः सफलकार्यकालाय शुभकामनाः ददामि अथ भविष्ये अस्माकं द्विपक्षीय सम्बन्धानां सुदृढीकरणाय सम्मिल्य कार्याचरणस्य आशां करोमि। केन्द्रीय गृह सहकारिता मंत्री अमित शाहः एषु दिनेषु गुजरात यात्रायाम् अस्ति। एतस्मिन् प्रवासक्रमे असौ गान्धीनगरे देशस्य प्रथमायाः सहकारिताधृतायाः भारत टैक्सी इत्याख्यायाः परिवहनसेवायाः शुभारम्भं कुर्यात्। भारत टैक्सी इत्येतस्याः शुभारम्भः गुजरात राज्यस्य अहमदाबाद, सूरत, द्वारका, वडोदरा, राजकोट, सोमनाथ, वलसाड, आनंद, जामनगर, भावनगर, नडियाद, जूनागढ़, मेहसाणा, अमरेली इत्येतेषु 14 प्रमुखनगरेषु करिष्यते।
एकस्मिन् मासे एव सम्पूर्णे गुजरातराज्ये एतस्याः परिवहनसुविधायाः विस्तारार्थं लक्ष्यं स्वीकृतमस्ति। एतस्मिन् कार्यक्रमे गुजरातस्य मुख्यमन्त्री भूपेन्द्र पटेलः, उपमुख्यमन्त्री हर्ष संघवी इत्यसौ विभिन्नसंस्थानानां प्रतिनिधयः अथ भारत टैक्सी इत्येतेन प्रकल्पेन सम्बद्धाः 4,000 सारथिनः सम्मिलिताः भवेयुः। एतस्य अनन्तरं गृहमन्त्री जनपद विकास समन्वयान्वीक्षण समित्याः उपवेशने अपि सहभागितां कुर्यात्। सहैव असौ गान्धीनगर लोकसभा क्षेत्रे अभियानस्य अन्तर्गतं सामूहिक वृक्षारोपण कार्यक्रमस्य अपि समीक्षां कुर्यात्। एतेन सममेव साबरमती विधानसभा क्षेत्रस्य रानीप अथ साबरमती इत्यनयोः स्थानयोः आयोजितासु जनसभासु अपि असौ उपस्थितः भवेत् इति। विदेशमन्त्री डॉक्टर एस जयशंकरः यूरोप महाद्वीपस्य विभिन्नेभ्यः देशेभ्यः समागतानां पत्रकाराणां प्रतिनिधिमण्डलं मिलितवान्। स्वीये सामाजिके सञ्जालपटले एक्स इत्यत्र मेलनस्य छायाचित्राणि प्रकाशयन् विदेशमन्त्री लिखितवान् यत् दिल्ल्यां यूरोप महाद्वीपस्य विभिन्नेभ्यः देशेभ्यः समागतानां पत्रकाराणां प्रतिनिधिमण्डलेन समं संवादावसरं प्राप्तवान्। अत्रान्तरे भारते समाचर्यमाणे व्यापक दूरगामी परिवर्तने वर्तमाने वैश्विक परिदृश्ये अथ भारत यूरोप मध्ये जायमाने सुदृढ़ सहयोगे सार्थक चर्चा समाचरिता। विदेशमन्त्री विश्वासं प्रकटयन् कथितवान् यत् एषः संवादः भारत यूरोप मध्ये विश्वास सहयोग सहभागितायै ऊर्जां प्रदास्यति। भारत भूटान देशयोः मध्ये शिक्षा कौशल विकासगतेषु क्षेत्रेषु सहयोगं संवर्धयितुम् उपक्रमः प्रारब्धः। केन्द्रीय शिक्षामन्त्री धर्मेन्द्र प्रधानः भूटान देशस्य शिक्षा कौशल विकास मन्त्रिणं युजांग डे थापा इत्येतं मिलितवान्। अत्रान्तरे नेतृद्वयम् अन्तरा शिक्षा कौशल विकास ज्ञान सहभागितां सुदृढयितुं विस्तृत चर्चा समाचरिता। धर्मेन्द्र प्रधानः उक्तवान् यत् भारत भूटान सम्बन्धाः समन्वित भविष्यस्य आकाङ्क्षायाम् अथ गहनाध्यात्मिक सम्बन्धेषु आधारिताः सन्ति। भारत भूटान देशौ सम्मिल्य ज्ञानाधारितस्य भविष्यस्य निर्माणं करिष्यतः येन युवानः शक्तिसम्पन्नाः भूत्वा समाजस्य निर्माणे महत्त्वपूर्णां भूमिकां निभालयन्तु। भारतीय जनता पार्टी इति दलेन पार्टी को जानिए इत्याख्यस्य दलाभिज्ञानपरस्य अभिज्ञानस्य अन्तर्गतं दिल्ली स्थिते मुख्यालये यूरोपीय संघस्य सदस्यदेशानाम् अभियानप्रमुखैः सह विशेषोपवेशनं विहितम्। एतस्मिन् अवधौ भाजपादलस्य राष्ट्रीयाध्यक्षः नितिन नवीनः प्रतिनिधिमण्डलेन सह मेलनं कृतवान् अथ तान् दलस्य कार्यप्रणालीं विचारधारां संघटनसम्बद्धविवरणं विज्ञापितवान्। उपवेशने राजनयसम्बद्धाः अधिकारिणः भाजपादलस्य संघटनात् आरभ्य एतस्य राजनीतिकयात्रां संघटनात्मिकसंरचनां सुशासनप्रारूपं च ज्ञातवन्तः। सहैव केन्द्रप्रशासनस्य प्रमुखयोजनानां विकासकार्याणां जनकल्याणकारी कार्यक्रमाणां च विवरणमपि तत्र उपस्थापितं गतम्। भाजपादलस्य विदेशविभागीयः दायित्ववान् कार्यकर्ता विजयः चौथाईवाले इत्यसौ उक्तवान् यत् एतस्य अभियानस्य उद्देश्यम् अस्ति यत् भारते कार्यरताः वैदेशिकाः राजनयसम्बद्धाधिकारिणः अथ अन्ताराष्ट्रियसमुदायजनाः भाजपादलस्य कार्यशैलीं संघटनम् अथ शासनप्रारूपम् अवगच्छन्तु इति। श्री अध्यक्ष श्री नितिन नवीन जी यूरोपियन यूनियन के 24 प्रमुख राजदूतों के साथ उनकी एक भेंटवार्ता हुई। उस भेंटवार्ता में श्री नितिन नवीन जी ने भाजपा के बारे में उसकी कार्यपद्धति, उसका ऑर्गेनाइजेशनल स्ट्रक्चर और पॉलिटिकल भारत के जो पॉलिटिकल इश्यूज है उसके बारे में एक विस्तृत जानकारी दी और बहुत ही इंटरेक्टिव सेशन रहा। और भारत के सामने जो आगे की चुनौतियां हैं और वैसे ही अपॉर्चुनिटीज़ है
इसके बारे में भी एक विस्तृत चर्चा हुई। असमराज्यस्य अनेकानि क्षेत्राणि जलप्लवेन दुष्प्रभावितानि सन्ति। बाजाली, धेमाजी, डिब्रूगढ़, लखीमपुर इत्येतेषु जनपदेषु अनेकानि स्थानानि जलमग्नानि सन्ति। जलप्लवेन 30 ग्रामाः प्रभाविताः सन्ति, येषु 74,000 जनाः जलप्लवेन प्रभाविताः सन्ति। प्रायः 20,700 हेक्टेयर मिता कृषिभूमिः जलमग्ना अस्ति। दक्षिण सालमारा मानकाचार इत्येतस्मिन् जनपदे ब्रह्मपुत्रनद्याः कारणेन अनेके परिवाराः स्वगृहाणि परित्यज्य सुरक्षितस्थानेषु गन्तुं विवशाः सन्ति। तावत् डिब्रूगढ़ जनपदस्य चाबुआ जनपदे सहायता सामग्रीणां वितरणकेन्द्रं स्थापितमस्ति। धेमाजी जनपदे अपि सहायता शिबिरम् उद्घाटितमस्ति। असमराज्यस्य गुवाहाटी नगरस्य नीलाचल पर्वते स्थिते कामाख्या मन्दिरे समाचर्यमाणस्य वार्षिकस्य अम्बुबाची मेलकस्य पवित्रानुष्ठानपुरस्सरं गतदिने समापनम् अभवत्। देशस्य सहस्राधिकाः श्रद्धालवः अथ तीर्थयात्रिणः एतस्मिन् पवित्रायोजने सम्मिलिताः अभवन्। कामाख्या देव्याः वार्षिकस्य रजस्वला कालस्य प्रतीकभूतम् एतत् मेलकं नारीशक्तेः अथ उर्वरतायाः उत्सवत्वेन आचर्यते। तावत् मन्दिरमेतत् निवृत्तिपरस्य अवधेः अनन्तरं देव्याः कामाख्यायाः विशेषपूजायाः अनन्तरं श्रद्धालुभ्यः पुनः उद्घाटितं जातम्। तावत् असमराज्यस्य राज्यपालः लक्ष्मणप्रसादाचार्यः अपि कामाख्यामन्दिरे पूजां विहितवान् अथ राज्यवासिभ्यः सुखसमृद्धिशान्तेः प्रार्थनां कृतवान्। मेरी माँ से प्रार्थना है, सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, माँ कश्चित् दुर्भाग् भवेत्। मुझे प्रसन्नता है, लाखों लोग माँ के प्रति आकर श्रद्धा का नमन कर रहे हैं और सभी उनके चरणों में अपना आस्था प्रकट कर रहे हैं। मुझे खुशी है, मेरा प्रशासन के लोग बड़ी मुस्तैदी के साथ सभी का दर्शन कराने की एक सुव्यवस्था किए हैं। मेरे प्रशासन के लोगों को भी मेरी शुभकामनाएं और मेरे राज्यवासियों को, सभी व्यवस्था से जुटे सभी हमारे पुरोहित, पुजारी और हमारे दर्शक सभी को मेरा बहुत अभिनंदन, शुभकामनाएं। शान्तिवार्ता मध्ये संयुक्तराज्य अमेरिका देशेन इरान देशमालक्ष्य आक्रमणं कृतं। तत्र स्ट्रेट ऑफ होर्मुज़ इत्यत्र परिवहनपोते जातस्य आक्रमणस्य प्रत्युत्तरे एतम् आक्रमणं कृतं गतम् इत्यपि वक्तव्यं समागतम्। संकटस्थितौ मित्रदेशानां सहयोगपरा भारतस्य नीतिः पुनरेकवारं विश्वस्य समक्षम् उदाहरणरूपा जाता अस्ति। भूकम्पनेन प्रभावितस्य वेनेजुएला देशस्य सहयोगार्थं भारतेन अमिस्ताद् इत्याख्यं सहायताभियानं समारब्धमस्ति। भारतीयवायुसेनायाः विशेषविमानद्वयं सहायतासामग्रीम् अत्याधुनिकं भीष्म क्यूब् इत्येतत् अथ भारतीयसेनायाः चिकित्सकीयदलं समेत्य वेनेजुएला देशं प्रति प्रेषितमस्ति। प्रियाः वार्तावली वीक्षकाः, संस्कृतजगता सम्बद्धः वार्तावलीति कार्यक्रमः अद्य सायं 7:30 डीडी न्यूज़ वाहिन्याम् अर्थात् अत्रैव प्रसारितः स्यात्। कार्यक्रमस्य पुनः प्रसारणं भवन्तः श्वः 7:00 प्रातःकाले द्रष्टुं शक्नुवन्ति। विद्या सर्वत्र पूज्यते। औपचारिकरूपेण संस्कृतभारती कैनडा पृथक् नॉन प्रॉफिट संस्था इति तु पञ्जीकृता 2014 मध्ये युगादिदिने। अवलोकयन्तु वार्तावलीं। शनिवासरे सायं 7:30। पुनः प्रसारणं रविवासरे प्रातः 7:00। एतेन सहैव वार्तासंस्करणमेतत् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।